श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणम् अयोध्याकाण्डं 20 सर्गः। तस्मिंस्तु पुरुषव्याघ्रे निष्क्रामति कृताञ्जलौ आर्तशब्दो महाञ्जज्ञे स्त्रीणामन्तः पुरे तदा कृत्येष्वचोदितः पित्रा सर्वस्यान्तः पुरस्य च गतिश्च शरणं चासीत् स रामोऽद्य प्रवत्स्यति। कौसल्यायां यथा युक्तो जनन्यां वर्तते सदा तथैव वर्तते स्मासु जन्म प्रभृति राघवः। न क्रुध्यत्यभिशप्तोऽपि क्रोधनीयानि वर्जयन् क्रुद्धान् प्रसादयन् सर्वान् स इतोऽद्य प्रवत्स्यति। अबुद्धिर्बत नो राजा जीवलोकं चरत्ययं यो गतिं सर्वभूतानां परित्यज्यति राघवम्। इति सर्वा महिष्यस्ता विवत्सा इव धेनवः पतिमाचुक्रुशुश्चापि सस्वनं चापि चुक्रुषुः। स हि चान्तः पुरे घोरम् आर्तशब्दं महीपतिः पुत्रशोकाभिसन्तप्तः श्रुत्वा व्यालीयतासने। रामस्तु भृशमायस्तो निःश्वसन्निव कुञ्जरः जगाम सहितो भ्राता मातुरन्तः पुरं वशी। सोपश्यत् पुरुषं तत्र वृद्धं परमपूजितम् उपविष्टं गृहद्वारि तिष्ठतश्चापरान् बहून्। दृष्ट्वैव तु तदा रामं ते सर्वे समुपस्थिताः जयेन जयतां श्रेष्ठं वर्धयन्ति स्म राघवम्। प्रविश्य प्रथमां कक्षां द्वितीयायां ददर्श सः ब्राह्मणान् वेदसम्पन्नान् वृद्धान् राज्ञाभिसत्कृतान्। प्रणम्य रामस्तान् वृद्धान् तृतीयायां ददर्श सः स्त्रियो बालाश्च वृद्धाश्च द्वाररक्षणतत्पराः। वर्धयित्वा प्रहिष्टास्ताः प्रविश्य च गृहं स्त्रियः न्यवेदयन्त त्वरितं राममातुः प्रियं तदा। कौसल्यापि तदा देवी रात्रिं स्थित्वा समाहिता प्रभाते चाकरोत्पूजां विष्णोः पुत्रहितैषिणी। साक्षौमवसना हृष्टा नित्यं व्रतपरायणा अग्निं जुहोति स्म तदा मन्त्रवत्कृतमङ्गला। प्रविश्य तु तदा रामो मातुरन्तः पुरं शुभं ददर्श मातरं तत्र हावयन्तीं हुताशनं। देवकार्यनिमित्तं च तत्रापश्यत् समुद्यतं दध्यक्षत घृतं चैव मोदकान् हविषस्तथा। लाजान् माल्यान् शुक्लानि पायसं कृसरं तथा समिधः पूर्णकुम्भाश्च ददर्श रघुनन्दनः। तां शुक्लक्षौमसंवीतां व्रतयोगेन कर्षितां
तर्पयन्तीं ददर्शाद्भिः देवतां वरवर्णिनीं सा चिरस्यात्मजं दृष्ट्वा मातृनन्दनमागतम् अभिचक्राम संहृष्टा किशोरं वडवा यथा समातरम् उपक्रान्ताम् उपसंगृह्य राघवः परिष्वक्तश्च बाहोभ्याम् अवघ्रातश्च मूर्धनि तम् उवाच दुराधर्षं राघवं सुतमात्मनः कौसल्यापुत्रवात्सल्यात् इदं प्रियहितं वचः वृद्धानां धर्मशीलानां राजर्षीणां महात्मनां प्राप्नुयायुश्च कीर्तिं च धर्मं प्राप्युचितं कुले सत्यप्रतिज्ञं पितरं राजानं पश्य राघव अद्यैव त्वां स धर्मात्मा यौवराज्येऽभिषेक्ष्यति दत्तमासनमालभ्य भोजनेन निमन्त्रितः मातरं राघवः किञ्चित् प्रसार्याञ्जलिम् अब्रवीत् स स्वभावविनीतश्च कौरवाच्च तथा नतः प्रस्थितो दण्डकारण्यम् आप्रष्टुम् उपचक्रमे देवि नूनं न जानीषे महद्भयम् उपस्थितम् इदं तव च दुःखाय वैदेह्या लक्ष्मणस्य च गमिष्ये दण्डकारण्यं किमनेनासनेन मे विष्टरासनयोग्यो हि कालोऽयं माम् उपस्थितः 14 हि वर्षाणि वत्स्यामि विजने वने कन्दमूलफलैर्जीवन् हित्वा मुनिवदामिषम् भरताय महाराजो यौवराज्यं प्रयच्छति मां पुनर्दण्डकारण्यं विवासयति तापसं षट्चाष्टौ च वर्षाणि वत्स्यामि विजने वने आसेवमानो वन्यानि फलमूलैश्च वर्तयन् सान्कृत्येव सालस्य यष्टिः परशुना वने पपात सहसा देवी देवतेव दिवश्च्युता तां दुःखोचितां दृष्ट्वा पतितां कदलीम् इव रामस्तुत्थापयामास मातरं गतचेतसम् उपावृत्योत्थितां दीनां वडवाम् इव वाहिताम् पांसुगुण्ठित सर्वाङ्गीं विममर्श च पाणिना सा राघवम् उपासीनं सुखार्ता सुखोचिता उवाच पुरुषव्याघ्रम् उपशृण्वती लक्ष्मणे यदि पुत्र न जायेथा मम शोकाय राघव न अस्मदुःखमतो भूयः पश्येयम् अहमप्रजाः एक एव हि वन्ध्यायाः शोको भवति मानसः अप्रजास्मीति संतापो न ह्यन्नः पुत्र विद्यते न दृष्टपूर्वं कल्याणं सुखं वा पतिपौरुषे अपि पुत्रे विपश्येयाम् इति रामास्थितं मया सा बहून्यमनोज्ञानी वाक्यानि हृदयच्छिदाम् अहं श्रोष्ये सपत्नीनाम् अवराणां परां सती अतो दुःखतरं किं नु
प्रमदानां भविष्यति। मम शोको विलापश्च यादृशोऽयमनन्तकः। त्वयि सन्निहितेऽप्येवम् अहमासं निराकृता। किं पुनः प्रोषिते तात ध्रुवं मरणमेव हि। अत्यन्तं निगृहीतास्मि भर्तुर्नित्यमसम्मता। परिवारेण कैकेय्याः समावाप्यथवा वरा। यो हि मां सेवते कश्चित् अपि वाप्यनुवर्तते। कैकेय्याः पुत्रमन्वीक्ष्य स जनो नाभिभाषते। नित्यक्रोधतया तस्याः कथं नु खरवादि तत्। कैकेय्या वदनं द्रष्टुं पुत्र शक्ष्यामि दुर्गता। 17 च वर्षाणि जातस्य तव राघव। अतीतानि प्रकाङ्क्षन्त्या मया दुःखपरीक्षयम्। तदक्षयं महद्दुःखं नोत्सहे सहितुं चिरात्। विप्रकारं सपत्नीनाम् एवं जीर्णापि राघव। अपश्यन्ति तव मुखं परिपूर्णशशिप्रभं। कृपणा वर्तयिष्यामि कथं कृपणजीविका। उपवासैश्च योगैश्च बहुभिश्च परिश्रमैः। दुःखसंवर्धितो मोघं त्वं हि दुर्गतया मया। स्थिरं नो हृदयं मन्ये ममेदं यन्न दीर्यते। प्रावृषीव महानद्याः स्पृष्टं कूलं नवाम्भसा। ममैव नूनं मरणं न विद्यते। न चावकाशोऽस्ति यमक्षये मम। यदन्तको दैव न मां जिहीर्षति। प्रसह्य सिंहो रुदतीं मृगीम् इव। स्थिरं हि नूनं हृदयं ममायसम्। न भेद्यते यद्भुवि नो विदीर्यते। अनेन दुःखेन च देहमर्पितं। ध्रुवं ह्यकाले मरणं न विद्यते। इदं तु दुःखं यदनर्थकानि मे। व्रतानि दानानि च संयमाश्च हि। तपश्च तप्तं यदपत्यकाम्यया। सुनिष्फलं बीजमिवोक्तमूषरे। यदि ह्यकाले मरणं यदृच्छया। लभेत कश्चिद् गुरुदुःखकर्षितः। गताहमद्यैव परेत संसदम्। विना त्वया धेनुरिवात्मजेन वै। अथापि किं जीवितमाद्य मे वृथा। त्वया विना चन्द्रनिभाननप्रभ। अनो व्रजिष्यामि वनं त्वयैव गौः। सुदुर्बलावस्यमिवाभिकाङ्क्षया। भृशं सुखम् अमर्षिता तदा। बहुविललाप समेक्ष्य राघवम्। व्यसनम् उपनिशाम्य सा महत्। सुतम् इव बद्धमवेक्ष्य किन्नरी।
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 20 सर्गः।